श्री गुरुभ्यो नमः हरि ओम। श्री आदि शंकराचार्य विरचित श्री हरि शरणाष्टकम्। येयं वदन्ति शिवमेव हि केचिदन्ये शक्तिं गणेशमपरे तु दिवाकरं वै रूपैस्तुतैरपि विभासि यतस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणे। नो सोदरो न जनको जननी न जाया नैवात्मजो न च कुलं विपुलं बलं वा संदृश्यते न किल कोऽपि सहायको मे तस्मात्त्वमेव शरणं मम शङ्खपाणे। नोपासिता मदमपास्य मया महान्तस्तीर्थानि चास्ति कदिया न हि सेवितानि देवार्चनं च विधिवन्न कृतं कदापि तस्मात्त्वमेव शरणं मम शङ्खपाणे। दुर्वासना मम सदा परिकर्षयन्ति चित्तं शरीरमपि रोगगणा दहन्ति संजीवनं च परहस्तगतं सदैव तस्मात्त्वमेव शरणं मम शङ्खपाणे। पूर्वं कृतानि दुरितानि मया तु यानि स्मृत्वा किलानि हृदयं परिकम्पते मे ख्याता च ते पतितपावनता तु यस्मात् तस्मात्त्वमेव शरणं मम शङ्खपाणे। दुःखं जरा जननजं विविधाश्च रोगाः खाकश्वसूकरजनिर्निरये च पातः ते विस्मृते फलमिदं विततं हि लोके तस्मात्त्वमेव शरणं मम शङ्खपाणे। नीचोऽपि पापबलितोऽपि विनिन्दितोऽपि ब्रूयात्तवाहमिति यस्तु किलैकवारं तं यच्च शीर्ष निजलोकमिति व्रतं ते तस्मात्त्वमेव शरणं मम शङ्खपाणे। वेदेषु धर्मवचनेषु तथागमेषु रामायणेऽपि च पुराणकदम्बके वा सर्वत्र सर्वविधिना गतितस्त्वमेव तस्मात्त्वमेव शरणं मम शङ्खपाणे। इति श्री आदिशंकराचार्य विरचितं श्रीहरिशरणाष्टकं समाप्तम्। हरि ओम। तत्सत्।